लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पांडेशवंशतिलकं केरले केळिविग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं
सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पांडेशवंशतिलकं केरले केळिविग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्र
प्रपूज्यं विश्ववंद्यं विष्णु शंभो प्रियं सुतं क्षिप्र प्रसाद निरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पांडेशवंशतिलकं केरले केळिविग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णु शंभो प्रियं सुतं क्षिप्र प्रसाद निरतं शास्तारं प्रणमाम्यहम्। स्वामी शरणमय्यप्पा।
मातंगगमनम् कारुण्यामृतपूरितम् सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्डेशवंशतिलकम् केरले केळिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनम् कारुण्यामृतपूरितम् सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। स्वामी शरणमय्यप्पा।
अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारम् शास्तारं प्रणमाम्यहम्। पाण्डेशवंशतिलकम् केरले केळिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारम् शास्तारं प्रणमाम्यहम्।
केशवं शतिलकम् केरले केलि विग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्डेशवं शतिलकं केरले केलि विग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। स्वामी शरणमय्यप्पा।
पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पाण्डेशवंशतिलकं केरले केळिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसति मानसे। स्वामी ये
कवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानंदं शास्तारं प्रणमाम्यहम्। विप्रपूज्यं विश्ववंद्यं विष्णुशंभो प्रियं सुतं क्षिप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम्। मत्तमातंगगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम्। अस्मत्कुलेश्वरं देवं अस्मच्छत्रुविनाशनं अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम्। पांडेशवंशतिलकं केरले केळिविग्रहं आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम्। पञ्चरत्नाख्यमेतद्यो नित्यं शुद्धः पठेन्नरः तस्य प्रसन्नो भगवान् शास्तावसती मानसे।